चैनल को शेयर करें, सब्सक्राइब करें, नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद। सिद्ध मंत्र तंत्र पर आपका स्वागत है। आज हम आपके सामने एक ऐसा मंत्र लेकर आए हैं जो त्रिदेवों की शक्ति को एक साथ जागरूक करता है, जो इस सृष्टि के सृजन, पालन और संहार तीनों के स्वामी सीधा संवाद स्थापित करता है। यह मंत्र है भगवान दत्तात्रेय का मनोकामना सिद्ध मंत्र। भगवान दत्तात्रेय ब्रह्मा, विष्णु और महेश के त्रिगुणात्मक स्वरूप वे परब्रह्म है, परमात्मा है। उनके एक ही दर्शन से जीव की समस्त उलझनें छिन्न हो जाती है। वे सिद्धों के सिद्ध है, नाथों के अधिनाथ है। जो साधक सच्चे मन से दत्तात्रेय की शरण में आता है, उनकी कोई भी मनोकामना अधूरी नहीं रहती। इस मंत्र में उत्पत्ति, स्थिति और प्रलय तीनों की शक्ति समाहित है। यह मंत्र परब्रह्म के उस स्वरूप का आह्वान करता है जो इस जगत के समस्त कौतुक अर्थात सभी चमत्कारों और रहस्यों का स्रोत है। जब साधक इस मंत्र का जप करता है तो वह केवल एक देवता को नहीं, बल्कि समस्त ब्रह्मांड की मूल चेतना को पुकारता है। अब जानते हैं इस मंत्र की साधना विधि। इस मंत्र का जप गुरुवार के दिन प्रारंभ करें। प्रातःकाल स्नान करके पीले वस्त्र धारण करें। सामने दत्तात्रेय भगवान का चित्र या यंत्र स्थापित करें। घी का दीपक प्रज्वलित करें और पीले पुष्प अर्पित करें। धूप अगरबत्ती से वातावरण शुद्ध करें। पूर्व या उत्तर दिशा की ओर मुख करके सुखासन में बैठे। मन को स्थिर करें, श्वास को साधे और फिर पूर्ण श्रद्धा के साथ इस मंत्र का जप करें। कम से कम एक माला अर्थात 108 बार। जप के पश्चात भगवान दत्तात्रेय से अपनी मनोकामना मन ही मन में निवेदन करें और प्रसाद के रूप में केले या मिठाई अर्पित करें। यह सनातन धर्म का वह अमृत ज्ञान है जो हमारे ऋषि मुनियों ने हजारों वर्षों की तपस्या से अर्जित किया और आज यह आप तक पहुंच रहा है। इस मंत्र को श्रद्धा और पूर्ण विश्वास के साथ जपे, भगवान की कृपा अवश्य बरसेगी। और साथियों, सिद्ध मंत्र तंत्र पर अब मेंबरशिप शुरू हो गई है। जो साधक इससे भी गहरी व्यक्तिगत और गोपनीय साधनाएं प्राप्त करना चाहते हैं, जो सीधे अपने प्रश्नों का उत्तर पाना चाहते हैं, वे आज ही हमारी मेंबरशिप ज्वाइन करें। नीचे लिंक दिया गया है। यह अवसर उन्हीं के लिए है जो साधना को जीवन का हिस्सा बनाना चाहते हैं। जय सनातन, जय नाथ, आदेश। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ओम परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्रसिद्धि। कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय। दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्म हरिहराय त्रिगुणात्मने सर्वकौतुक दर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ। परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्तिस्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रेयाय नमः। मंत्रतंत्र सिद्धि। कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। ॐ परब्रह्म परमात्मने नमः। उत्पत्ति स्थिति प्रलयकराय ब्रह्महरिहराय त्रिगुणात्मने सर्वकौतुकदर्शय दर्शय दत्तात्रयाय नमः। मन्त्रतन्त्रसिद्धि कुरु कुरु स्वाहा। चैनल को शेयर करें, सब्सक्राइब करें। नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद।